ॐ श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। श्रीमद्भगवद्गीता शांकर भाष्यम पंचमोऽध्यायः पंचमः अध्यायः। कर्मण्यकर्म यः पश्येत् इत्यारभ्य सः युक्तः कृत्स्नकर्म कृत् ज्ञानाग्निदग्धकर्माणं शारीरं केवलं कर्म कुर्वन् यदृच्छालाभसन्तुष्टः ब्रह्मार्पणं ब्रह्महविः कर्मजान् विद्धितान् सर्वान् सर्वं कर्माखिलं पार्थ ज्ञानाग्निः सर्वकर्माणि योगसन्न्यस्तकर्माणम् इति एतैः वचनैः सर्वकर्मसन्न्यासम् अवोचत् भगवान्। छित्त्वा चित्त्वैनं संशयं योगमातिष्ठ इति अनेन वचनेन योगं च कर्मानुष्ठानलक्षणम् अनुतिष्ठ इति उक्तवान्। तयोः उभयोः च कर्मानुष्ठानकर्मसन्न्यासयोः स्थितिगतिवत् परस्परविरोधात् एकेन सह कर्तुम् अशक्यत्वात् कालभेदेन च अनुष्ठानविधानाभावात् अर्थात् एतयोः अन्यतरकर्तव्यताप्राप्तौ सत्यां यत् प्रशस्यतरम् एतयोः कर्मानुष्ठानकर्मसन्न्यासयोः तत् कर्तव्यं न इतरत् इत्येवं मन्यमानः प्रशस्यतर बुभुत्सया अर्जुन उवाच सन्न्यासं कर्मणां कृष्ण इत्यादिना। ननु च आत्मविदः ज्ञानयोगेन निष्ठां प्रतिपिपादयिषन् पूर्वोदाहृतैः वचनैः भगवान् सर्वकर्मसन्न्यासम् अवोचत् न तु अनात्मज्ञस्य। अतः च कर्मानुष्ठानकर्मसन्न्यासयोः भिन्नपुरुषविषयत्वात् अन्यतरस्य प्रशस्यतरत्वबुभुत्सया अयं प्रश्नः अनुपपन्नः। सत्यम् एव त्वद् अभिप्रायेण प्रश्नः न उपपद्यते। प्रष्टुः स्वाभिप्रायेण पुनः प्रश्नः युज्यते एव इति वदामः। कथं? पूर्वोदाहृतैः वचनैः भगवता कर्मसन्न्यासस्य कर्तव्यतया विवक्षितत्वात् प्राधान्यम् अंतरेण च कर्तारं तस्य कर्तव्यता कर्तव्यत्वासंभवात् अनात्मवित् अपि कर्ता पक्षे प्राप्तः अनुद्यतः एव। न पुनः आत्मवित् कर्तृकत्वम् एव सन्न्यासस्य विवक्षितम् इति एवं मन्वानस्य अर्जुनस्य कर्मानुष्ठानकर्मसन्न्यासयोः अविद्वत् पुरुषकर्तृकत्वम् अपि अस्ति इति
पूर्वोक्तेन प्रकारेण तयोः परस्परविरोधात् अन्यतरस्य कर्तव्यत्वे प्राप्ते प्रशस्यतरं च कर्तव्यं न इतरत् इति विविदिषया प्रश्नः न अनुपपन्नः। प्रति वचन वाक्यार्थ निरूपणेन अपि प्रष्टुः अभिप्रायः एवं एव इति गम्यते। कथं संन्यासकर्मयोगौ निःश्रेयसकरौ तयोः तु कर्मयोगः विशिष्यते इति प्रतिवचनम्। एतत् निरूप्यं किम् अनेन आत्मवित् कर्तृकयोः संन्यासकर्मयोगयोः निःश्रेयसकरत्वं प्रयोजनम् उक्त्वा तयोः एव कुतश्चित् विशेषात् कर्मसन्न्यासात् कर्मयोगस्य विशिष्टत्वम् उच्यते। आहोस्वित् अनात्मवित् कर्तृकयोः संन्यासकर्मयोगयोः तद् उभयम् उच्यते इति। किंच अतः यदि आत्मवित् कर्तृकयोः कर्मसन्न्यासकर्मयोगयोः निःश्रेयसकरत्वं तयोः तु कर्मसन्न्यासात् कर्मयोगस्य विशिष्टत्वम् उच्यते। यदि वा अनात्मवित् कर्तृकयोः संन्यासकर्मयोगयोः तत् उभयम् उच्यते इति। अत्र उच्यते आत्मवित् कर्तृकयोः संन्यासकर्मयोगयोः असंभावात् तयोः निःश्रेयसकरत्ववचनं तदीयाच्च कर्मसन्न्यासात् कर्मयोगस्य विशिष्टत्वाभिधानम् इति एतत् उभयम् अनुपपन्नम्। यदि अनात्मविदः कर्मसन्न्यासः तत्प्रतिकूलश्च कर्मानुष्ठानलक्षणः कर्मयोगः सम्भवेताम् तदा तयोः निःश्रेयसकरत्वोक्तिः कर्मयोगस्य च कर्मसन्न्यासात् विशिष्टत्वाभिधानम् इत्येतत् उभयम् उपपद्येत। आत्मविदः तु संन्यासकर्मयोगयोः असंभावात् तयोः निःश्रेयसकरत्वाभिधानं कर्मसन्न्यासाच्च कर्मयोगः विशिष्यते इति च अनुपपन्नम्। अत्र आह किम् आत्मविदः संन्यासकर्मयोगयोः उभयोः अपि असंभवः? आहोस्वित् अन्यतरस्य असंभवः। यदा च अन्यतरस्य असंभवः तदा किं कर्मसन्न्यासस्य उत कर्मयोगस्य इति असंभवे कारणं च वक्तव्यम् इति। अत्र उच्यते आत्मविदः निवृत्ति मिथ्याज्ञानत्वात् विपर्ययज्ञानमूलस्य कर्मयोगस्य असंभवः स्यात्। जन्मादि सर्वविक्रियारहितत्वेन निष्क्रियम् आत्मानम् आत्मत्वेन यः वेत्ति तस्य आत्मविदः सम्यक् दर्शनेन अपास्तमिथ्याज्ञानस्य निष्क्रियात्मस्वरूपावस्थानलक्षणं सर्वकर्मसन्न्यासम् उक्त्वा तद्विपरीतस्य मिथ्याज्ञानमूलकर्तृत्वाभिमानपुरस्सरस्य सक्रियात्मस्वरूपावस्थानरूपस्य कर्मयोगस्य इह गीताशास्त्रे तत्र तत्र आत्मस्वरूपनिरूपणो निरूपणप्रदेशेषु सम्यग्ज्ञानमिथ्याज्ञानतत्कार्यविरोधात् अभावः प्रतिपद्यते। यस्मात् तस्मात् आत्मविदः
निवृत्तमिथ्याज्ञानस्य विपर्ययज्ञानमूलः कर्मयोगः न संभवति इति युक्तम् उक्तं स्यात्। केषु केषु पुनः आत्मस्वरूपनिरूपणप्रदेशेषु आत्मविदः कर्माभावः प्रतिपाद्यते इति अत्र उच्यते। अविनाशी तु तत् इति प्रकृत्य य एनं वेत्ति हन्तारं वेदाविनाशिनं नित्यम् इत्यादौ तत्र तत्र आत्मविदः कर्माभावः उच्यते। ननु च कर्मयोगे अपि आत्मस्वरूपनिरूपणप्रदेशेषु तत्र तत्र प्रतिपाद्यते एव। तत् यथा तस्माद्युध्यस्व भारत स्वधर्ममपि चावेक्ष्य कर्मण्येवाधिकारस्ते इत्यादौ। अतः च कथम् आत्मविदः कर्मयोगस्य असंभवः स्यात् इति अत्र उच्यते। सम्यक् ज्ञान मिथ्या ज्ञान तत्कार्य विरोधात् ज्ञानयोगेन सांख्यानाम् इति अनेन सांख्यानाम् आत्मतत्त्वविदाम् अनात्मवित् कर्तृक कर्मयोग निष्ठातः निष्क्रियात्म स्वरूपावस्थान लक्षणायाः ज्ञानयोग निष्ठायाः पृथक्करणात् कृतकृत्यत्वेन आत्मविदः प्रयोजनान्तराभावात् तस्य कार्यं न विद्यते इति कर्तव्यान्तराभाववचनाच्च न कर्मणारम्भात् संन्यासस्तु महाबाहो दुःखमाप्तुमयो गतः इत्यादिना च आत्मज्ञानाङ्गत्वेन कर्मयोगस्य विधानात् योगारूढस्य तस्यैव शमः कारणमुच्यते इति अनेन च उत्पन्न सम्यक् दर्शनस्य कर्मयोगाभाववचनात् शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् इति च शरीरस्थितिकारणातिरिक्तस्य कर्मणः निवारणात् नैव नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्वविद् इति अनेन च शरीरस्थितिमात्र प्रयुक्तेष्वपि दर्शनश्रवणादिकर्मसु आत्मयाथात्म्यविदः करोमि इति प्रत्ययस्य चेतः समाहितचेतस्तया सदा अकर्तव्यत्वोपदेशात् आत्मतत्त्वविदः सम्यक् दर्शन विरूढ़ मिथ्या ज्ञान हेतुकः कर्मयोगः स्वप्ने अपि न संभावयितुं शक्यते यस्मात् तस्मात् अनात्मवित् कर्तृकयोः एव संन्यास कर्मयोगयोः निःश्रेयसकरत्ववचनम् तदीयाच्च कर्मसन्न्यासात् पूर्वोक्तात्मवित् कर्तृक सर्वकर्म संन्यास विलक्षणात् सत्येव कर्तृत्व विज्ञाने कर्म एकदेश विषयात् यम नियमादि सहितत्वेन च दुरनुष्ठेयात् सुकरत्वेन च कर्मयोगस्य विशिष्टत्वाभिधानम् इत्येवं प्रतिवचन वाक्यार्थ निरूपणेनापि पूर्वोक्तः प्रष्टुः अभिप्रायः निश्चीयते इति स्थितम्। जायसी चेत् कर्मणस्ते इत्यत्र ज्ञानकर्मणोः सह असंभवे यच्छ्रेयः एतयोः तद्ब्रूहि इत्येवं पृष्टः अर्जुनेन भगवान् सांख्यानां सन्यासिनां ज्ञानयोगेन निष्ठा पुनः कर्मयोगेन योगिनां निष्ठा प्रोक्त इति निर्णयं चकार।
न च सन्न्यसनादेव केवलात् सिद्धिं समधिगच्छति इति वचनात् ज्ञानसहितस्य सिद्धिसाधनत्वम् इष्टं कर्मयोगस्य च विधानात् ज्ञानरहितस्य सन्न्यासः श्रेयान् किं वा कर्मयोगः श्रेयान् इति एतयोः विशेष बुभुत्सया। अर्जुन उवाच सन्न्यासं कर्मणां कृष्ण पुनर्योगं च शंससि यच्छ्रेय एतयोरेकं तन्मे ब्रूहि सुनिश्चितम्। सन्न्यासं परित्यागं कर्मणां शास्त्रीयाणाम् अनुष्ठेयविशेषाणां शंससि प्रशंससि कथयसि इत्येतत् पुनः योगं च तेषाम् एव अनुष्ठानम् अवश्य कर्तव्यं संशसि अतः मे कतरत् श्रेयः इति संशयः। किम कर्मानुष्ठानं श्रेयः किं वा तद्धानम् इति प्रशस्यतरं च अनुष्ठेयम् अतः च यत् श्रेयः प्रशस्यतरम् एतयोः कर्मसन्न्यास कर्मयोगयोः यदनुष्ठानात् श्रेयो वाप्तिः मम स्यात् इति मन्यसे तद् एकम् अन्यतरं सः एकपुरुष्ठा एकपुरुषानुष्ठान एकपुरुषानुष्ठेयत्वासंभवात् मे ब्रूहि सुनिश्चितम् अभिप्रेतं तव इति स्वाभिप्रायम् आचक्षाणः निर्णयाय श्रीभगवानुवाच। श्रीभगवानुवाच सन्न्यासः कर्मयोगश्च निःश्रेयस्करावुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते। सन्न्यासः कर्मणां परित्यागः कर्मयोगः तेषाम् अनुष्ठानं तौ उभौ अपि निःश्रेयसकरौ मोक्षं कुर्वाते ज्ञानोत्पत्ति हेतुत्वेन उभौ यद्यपि निःश्रेयसकरौ तथापि तयोस्तु निःश्रेयस हेत्वोः कर्मसन्न्यासात् केवलात् कर्मयोगः विशिष्यते इति कर्मयोगं स्तौति। कस्मात् इति आह ज्ञेयः स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। ज्ञेयः ज्ञातव्यः सः कर्मयोगी नित्यसन्न्यासी इति यः न द्वेष्टि किंचित् न काङ्क्षति दुःख सुखे तत्साधने च एवं विधः यः कर्मणि वर्तमानः अपि सः नित्यसन्न्यासी इति ज्ञातव्यः इत्यर्थः। निर्द्वन्द्वः द्वन्द्ववर्जितः हि यस्मात् महाबाहो सुखं बन्धात् अनायासेन प्रमुच्यते। संन्यास कर्मयोगयोः भिन्नपुरुषानुष्ठेययोः विरुद्धयोः फले अपि विरोधः युक्तः न तु उभयोः निःश्रेयसकरत्वम् एव इति प्राप्ते इदम् उच्यते। सांख्ययोगौ पृथक् बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम्। सांख्ययोगौ पृथक् विरुद्ध भिन्न फलौ बालाः प्रवदन्ति न पण्डिताः पंडिताः तु ज्ञानिनः एकं फलम् अविरुद्धम् इच्छन्ति। कथम् एकमपि सांख्ययोगयोः सम्यक् आस्थितः सम्यक् अनुष्ठितवान् इत्यर्थः। उभयोः विन्दते फलम् उभयोः
तदेव हि निःश्रेयसं फलम् अतः न फले विरोधः अस्ति। ननु संन्यासकर्मयोगशब्देन प्रस्तुत्य सांख्ययोगयोः फल एकत्वं कथम इह अप्रकृतं ब्रवी इति। नैषः दोषः न एषः दोषः। यद्यपि अर्जुनेन संन्यासं कर्मयोगं च केवलम् अभिप्रेत्य प्रश्नः कृतः, भगवानः तु तत् अपरित्यागेन एव स्वाभिप्रेतं च विशेषं संयोज्य शब्दान्तरवाच्यतया प्रतिवचनं ददौ सांख्ययोगौ इति। तौ एव संन्यासकर्मयोगौ ज्ञानतदुपायसमबुद्धित्वादिसंयुक्तौ सांख्ययोगशब्दवाच्यौ इति भगवतः मतम्। अतः न अप्रकृत प्रक्रिया इति। एकस्यापि सम्यक् अनुष्ठानात् कथम उभयोः फलं विन्दते इति उच्यते। यत्सांख्यैः प्राप्यते स्थानं तद्योगैरपि गम्यते। एकं सांख्यं च योगं च यः पश्यति स पश्यति। यत् सांख्यैः ज्ञाननिष्ठैः सन्न्यासिभिः प्राप्यते स्थानं मोक्षाख्यं तत् योगैः अपि ज्ञानप्राप्ति उपायत्वेन ईश्वरे समर्प्य कर्माणि आत्मनः फलम् अनभिसन्धाय अनुतिष्ठन्ति ये ते योगाः योगिनः तैः अपि परमार्थ ज्ञान संन्यास प्राप्ति द्वारेण गम्यते इति अभिप्रायः। अतः एकं सांख्यं च योगं च यः पश्यति फलैकत्वात् सः पश्यति सम्यक् पश्यति इत्यर्थः। एवं तरी योगात् संन्यासः एव विशिष्यते। कथम? तर्हि इदम् उक्तम् तयोः तु कर्मसन्न्यासात् कर्मयोगः विशिष्यते इति। शृणु तत्र कारणम्। त्वया पृष्टं केवलं कर्मसन्न्यासं कर्मयोगं च अभिप्रेत्य तयोः अन्यतरः कः श्रेयान् इति। तद् अनुरूपं प्रतिवचनं मया उक्तं कर्मसन्न्यासात् कर्मयोगः विशिष्यते इति। ज्ञानम् अनपेक्ष्य। ज्ञानापेक्षः तु सन्न्यासः सांख्यम् इति मया अभिप्रेतः। परमार्थयोगः च सः एव। यस्तु कर्मयोगः वैदिकः स च तादर्थ्यात् योगः सन्न्यासः इति च उपचर्यते। कथं तादर्थ्यम् इति उच्यते। सन्न्यासस्तु महाबाहो दुःखमाप्तुमयो गतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति। सन्न्यासः तु पारमार्थिकः। हे महाबाहो, दुःखम् आप्तुं प्राप्तुम् अयोगतः योगेन विना योगयुक्तः वैदिकेन कर्मयोगेन ईश्वर समर्पित रूपेण फल निरपेक्षेण युक्तः मुनिः मननात् ईश्वर स्वरूपस्य मुनिः ब्रह्म परमात्मज्ञाननिष्ठा लक्षणत्वात् प्रकृतः सन्न्यासः ब्रह्म उच्यते। न्यासः इति ब्रह्मा ब्रह्मा हि परः इति श्रुतेः। ब्रह्म परमार्थ संन्यासं परमार्थ ज्ञान निष्ठा लक्षणं नचिरेण क्षिप्रमेव अधिगच्छति प्राप्नोति। अतः मया उक्तं कर्मयोगः विशिष्यते। यदा पुनः अयं सम्यक् ज्ञान प्राप्त्युपायत्वेन प्राप्ति उपायत्वेन योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः
सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते। योगयुक्तः योगेन युक्तः योगयुक्तः विशुद्धात्मा विशुद्धसत्त्वः विजितात्मा विजितदेहः विजितेन्द्रियः सर्वभूतात्मभूतात्मा सर्वेषां ब्रह्मादीनां स्तम्भपर्यन्तानां भूतात्मा आत्मभूतः आत्मा प्रत्यक् चेतनः यस्य सः सर्वभूतात्मभूतात्मा सम्यग्दर्शि इत्यर्थः। सः तत्रैव वर्तमानः लोकसंग्रहाय कर्म कुर्वन् अपि न लिप्यते न कर्मभिः बध्यते इत्यर्थः। न च असौ परमार्थतः करोति इति अतः नैव किंचित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यै शृण्वन् स्पृशै जिघ्रन् अश्नन् गच्छन् स्वपै प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् नैव किंचित् करोमि इति युक्तः समाहितः सन् मन्येत चिन्तयेत् तत्त्ववित् आत्मनः याथात्म्यं तत्त्वं वेत्ति इति तत्त्ववित् परमार्थदर्शी इत्यर्थः। कदा कथं वा तत्त्वम् अवधारयन् मन्येत इति उच्यते। पश्यन् इति मन्येत इति पूर्वेण सम्बन्धः। यस्य एवं तत्त्वविदः सर्वकार्यकरणचेष्टासु कर्मसु अकर्म एव पश्यतः सम्यक् दर्शिनः तस्य सर्वकर्मसन्न्यासे एव अधिकारः कर्मणः अभावदर्शनात्। न हि मृगतृष्णिकायाम् उदकबुद्ध्या पानाय प्रवृत्तः उदकाभावज्ञानेऽपि तत्रैव पानप्रयोजनाय प्रवर्तते। यः तु पुनः अतत्त्ववित् प्रवृत्तश्च कर्मयोगे ब्रह्मण्याधाय कर्माणि संगं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्भसा। ब्रह्मणि ईश्वरे आधाय निक्षिप्य तदर्थं कर्म करोमि इति भृत्य इव स्वाम्यर्थं सर्वाणि कर्माणि मोक्षे अपि फले संगं त्यक्त्वा करोति यः सर्वकर्माणि लिप्यते न स पापेन न संबध्यते पद्मपत्रम् इव अंभसा उदकेन केवलं सत्त्वशुद्धिमात्रम् एव फलं तस्य कर्मणः स्यात्। यस्मात् कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति संगं त्यक्त्वात्मशुद्धये। कायेन देहेन मनसा बुद्ध्या च केवलैः ममत्ववर्जितैः ईश्वराय एव कर्म करोमि न मम फलाय इति ममत्वबुद्धिशून्यैः इन्द्रियैः अपि केवलशब्दः कायादिभिः अपि प्रत्येकं संबध्यते। सर्वव्यापारेषु ममतावर्जनाय योगिनः कर्मिणः कर्म कुर्वन्ति संगं त्यक्त्वा फलविषयम् आत्मशुद्धये सत्त्वशुद्धये इत्यर्थः। तस्मात् तत्रैव तव अधिकारः इति कर्म कुरु कर्म एव। यस्माच्च युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्तः कामकारेण
फले सक्तो निबध्यते। युक्तः ईश्वराय कर्माणि करोमि न मम फलाय इत्येवं समाहितः सन् कर्मफलं त्यक्त्वा परित्यज्य शान्तिं मोक्षाख्याम् आपनोति नैष्ठिकीं निष्ठायां भवां सत्त्वशुद्धिज्ञानप्राप्ति सर्वकर्मसन्न्यास ज्ञाननिष्ठाक्रमेण इति वाक्यशेषः। यस्तु पुनः अयुक्तः असमाहितः कामकारेण करणं कारः कामस्य कारः कामकारः तेन कामकारेण कामप्रेरिततया इत्यर्थः। कामप्रेरिततया इत्यर्थः। मम फलाय इदं करोमि कर्म इत्येवं फले सक्तः निबध्यते। अतः त्वं युक्तः भव इत्यर्थः। यस्तु परमार्थदर्शी सः। सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वशि नवद्वारे पुरे देहि नैव कुर्वन्न कारयन्। सर्वाणि कर्माणि सर्वकर्माणि सन्न्यस्य परित्यज्य नित्यं नैमित्तिकं काम्यं प्रतिषिद्धं च तानि सर्वाणि कर्माणि मनसा विवेकबुद्ध्या कर्मादौ अकर्मसन्दर्शनेन सन्ति संत्यज्य इत्यर्थः। आस्ते तिष्ठति सुखं त्यक्तवाङ्मनः मनः कायचेष्टः निरायासः प्रसन्नचित्तः आत्मनः अन्यत्र निवृत्तसर्वबाह्यप्रयोजनः इति सुखम् आस्ते इति उच्यते। वशी जितेन्द्रियः इत्यर्थः। क्व कथम आस्ते इति आह नवद्वारे पुरे सप्त शीर्षण्यानि आत्मनः उपलब्धिद्वाराणि अर्वाक् द्वे मूत्र पुरीश विसर्गार्थे तैः द्वारैः नवद्वारं पुरमुच्यते शरीरम् पुरम् इव पुरम् आत्म एकस्वामिकं तदर्थप्रयोजनैः च इन्द्रियमनोबुद्धिविषयैः अनेकफलविज्ञानस्य उत्पादकैः पौरैः इव अधिष्ठितं तस्मिन् नवद्वारे पुरे देहि सर्वं कर्म सन्न्यस्य आस्ते। किं विशेषणेन? सर्वः हि देही सन्न्यासी असन्न्यासी वा देहे एव आस्ते। तत्र अनर्थक विशेषणम् इति उच्यते। यः तु अज्ञः देही देहेन्द्रिय संघात मात्रात्मदर्शी सः सर्वः अपि गेहे भूमौ आसने वा आसे इति मन्यते। न हि देहमात्रत्वदर्शिनः गेहे इव देहे आसे इति प्रत्ययः संभवति। देहादि संघात व्यतिरिक्तात्मदर्शिनः तु देहे आसे इति प्रत्ययः उपपद्यते। परकर्मणां च परस्मिन् आत्मनि अविद्यया अध्यारोपितानां विद्यया विवेकज्ञानेन मनसा सन्न्यासः उपपद्यते। उत्पन्न विवेक ज्ञानस्य सर्वकर्मसन्न्यासिनः अपि गेहे इव देहे एव नवद्वारे पुरे आसन् प्रारब्धफलकर्म संस्कार शेषानुवृत्त्या देहः एव विशेषविज्ञानोत्पत्तेः देहे एव आस्ते इति अस्ति एव विशेषणफलम्। विद्वत्
अविद्वत् प्रत्ययभेदापेक्षत्वात् यद्यपि कार्यकरणकर्माणि अविद्यया आत्मनि अध्यारोपितानि संन्यास्ते इत्युक्तम् तथापि आत्मसमवायी तु कर्तृत्व कारयितृत्वं च स्यात् इति आशंक्य आह नैव कुर्वन् स्वयं न च कार्यकरणानि कारयन् क्रियासु प्रवर्तयन् किं यत्तत् कर्तृत्वं कार्य कारयितृत्वं च देहिनः स्वात्मसमवायी सत् संन्यासात् न संभवति यथा गच्छतः गतिः गमनव्यापार परित्यागे न स्यात् तद्वत् किं वा स्वतः एव आत्मनः न अस्ति इति अत्र उच्यते न अस्ति आत्मनः स्वतः कर्तृत्वं कारयितृत्वं च उक्तं हि अविकार्योऽयमुच्यते शरीरस्थोऽपि न करोति न लिप्यते इति ध्यायति इव लेलायति इव इति श्रुतेः किंच न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते न कर्तृत्वं स्वतः कुरु इति न इति न अपि कर्माणि रथघटप्रासादादीनि ईप्सिततमानि लोकस्य सृजति उत्पादयति प्रभुः आत्मा न अपि रथादि कृतवतः तत्फलेन संयोगः न कर्मफल संयोगम यदि किंचिदपि स्वतः न करोति न कारयति च देहि कह तरि कुर्वन् कारयंश्च प्रवर्तते इति उच्यते स्वभावस्तु स्वो भावः स्वभावः अविद्यालक्षणा प्रकृतिः माया प्रवर्तते दैवी ही इत्यादिना वक्ष्यमाणा ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ओम शांति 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 हरि ओम।